अन्नः सन्तोष्मदे मधुनक्तमदशोषे मातिर्भावन्तनः मधुतौर्यस्तनभिदः मधुमागम् अलाभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ स्वादवो भवस्वाय दिव्यजन्मने स्वादर्विन्द्राय शुभवेदनाम्ने स्वादर्मित्राय वरुणाय वायुवे बृहस्पतये मधुमागं मदाभ्यः ईशानां सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणाधिपते ब्रह्मा शिवो मे हस्तो सदाशिवो शुद्धोदकस्नानं समर्पयामि। ॐ पैतं मृत्युरमृतं न कन्वै वस्वतः अभ्यं कृणातः वनस्पतिना यश्यन्नपदहे परं मृत्य अनपरेः पन्तामस्तश्वयो देवयो नादः चक्षुष्पदे शृण्वते प्रतिमोदवीरान् याते सहस्रदाश मृत्युघन्तवे तारज्ञस्य मृत्युवे स्वाहा ॐ नमो भगवते मृत्युन्ने पाहि। रण्यमात्रं मदहो मणन्तदातमदौ योसानीते कथा ब्रह्मणोपहरति एकतेजमानः यस्तेजो ददाति। ఓకే చేసిన సమయం ఓకే ఇంకా మైన్ గడ్డీరు పసుపు కుంకుమ చాలా అభిషేకాలు అంటే షోడశము కావాల దేవునికి. ఫుల్ వీడియో తీసేదా ఓకే ఉన్నాను సార్. వెరీ గుడ్ వేయండి అట్లా మొక్కటి వాళ్ళు అవును. या परनेर्य अपाला पुष्टयाश्च पुष्पणीगे बृहस्पतये प्रतुस्थान मञ्जलकम्मसः त्र्यम्बकं विजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारकमिबन्धनां मृत्योर्मुक्षीयममृतातः ॐ फलोदकस्नानं समर्पयामि। ॐ मानस्ताकेन मान अर्धकं मानुक्षन्तमितमानः मोदवीरानः आरम्भदर्क्षन्द्रयज्ञं राविष्टः दीक्षदण्डोदकस्नानं समर्पयामि। दीक्षदण्डोदकस्नानं समर्पयामि। ॐ गौरी मया सलिलादिचक्षुषे एकपदे द्विपदे साचतुष्पदे अष्टापदे नवपदे बहूषे सहस्राक्षा परं यवन् हरिद्रोदकस्नानं समर्पयामि। हरिद्रोदकस्नानं समर्पयामि। हरिद्रोदकस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी गौरी नारायणे नमोस्तुते। कुंकुमोदकस्नानं समर्पयामि। नमस्ते हस्त भगवन् विश्वेश्वराय त्र्यंबकाय त्रिपुरांधकाय त्रिकालाय कालाग्नि रुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। भस्मोदकस्नानं समर्पयामि।
भस्मोदकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। ओम ऐं ह्रीं श्रीं श्रीवासुदेव श्रीवासुदेवपरमेश्वरे नमः। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ओम ऐं ह्रीं श्रीं श्रीवासुदेवकन्यकापरमेश्वरे नमः। श्रीवासुदेवकन्यकापरमेश्वरे नमः। ओम गन्धद्वारं ददर्शां नित्यपुष्पाङ्गरेषणे ईश्वरेकं सर्वभूतानां नामोपस्वयश्रियं गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवते। चन्द्रभासा पुष्पं पुष्पवान् प्रजावान् पशुवान् भवते। पुष्पोदकस्नानं समर्पयामि। సమయ ఇక్కడ తిరగండి ఇద్దరు సమయ